सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द नारायणाखिल गुरु भगवन्नमस्ते इति श्रीमद्भागवत महापुराणं षष्ठस्कन्धः अथ द्वितीयोऽध्यायः। श्रीशुक उवाच एवं ते भगवद्भूताः यमदूताभिभाषितम् उपधार्यात् तान् राजन् प्रत्याहुर्नयकोविदाः। विष्णुदूता ऊचुः अहो कष्टं धर्मदृशाम् अधर्मस्पृशते सभां यत्राधन्येष्वपापेषु दण्डो यैर्ध्रियते वृथा। प्रजानां पितरो ये च शास्ताराः साधवः समाः यदि स्यात्तेषु वैषम्यं कं यान्ति शरणं प्रजाः। यद्यथाचरति श्रेयान् इतरस्तत्तदीहते स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते। यस्याङ्के शिराधाय लोकस्वपिति निर्वृतः स्वयं धर्ममधर्मं वा न हि वेदयता पशुः। स कथं यर्पितात्मानं कृतमैत्रमचेतनं विश्रम्भणीयो भूतानां सगृणो द्रोक्तुमर्हति। अयं हि कृतनिर्वेशो जन्म कोड्यं हसामपि यद्व्याजहार विवशो नाम स्वस्ययनं हरेः। एतेनैव हि घोनोऽस्य कृतं स्यादघनिष्कृतं यदा नारायणायेति जगादचतुरक्षरं स्तेन सुरापो मित्रदृग् ब्रह्मः गुरुतल्पगः श्रीराजपितृगोहन्ता ये च पातकिनोपरे। सर्वेषामप्यगवताम् इदं एवं सुनिष्कृतं नाम व्याहरणं विष्णोः यतस्तद्विषया मतिः। न निष्कृतैरुदितैर्ब्रह्मवादिभिः तथा विशुध्यत यघवान् व्रतादिभिः। यथा हरेर्नाम पतेरुदाहृतैः तदुत्तमश्लोकगुणोपलम्बकम् नैकान्तिकं तद्धिकृतेऽपि निष्कृते मनः पुनर्धावति चेद सत्पते। तत्कर्म निर्हारमभित्सतां हरेः गुणानुवातः खलु सत्त्वभावनः। अतैनं मापणयत कृताशेषाघनिष्कृतं यधसौ भगवन्नाम म्रियमाणः समग्रहीत्। साङ्केत्यं पारिहास्यं वा स्तोमं हेलनम् एव वा वैकुण्ठनामग्रहणम् अशेषागहरं विदुः। पतितस्थलितो भग्नः सन्दष्टस्तप्ताहतः हरिर्यज्ञवशेनाः पुमान्नार्हति यातनां। गुरूणां च लघूनां च गुरूनि च लघूनि च प्रायश्चित्तानि पापानां ज्ञात्वोक्तानि महर्षिभिः। तैस्तान्यगानि पूयन्ते तपोदानजपादिभिः न धर्मजं तद्धृदयं तदपीशाङ्घ्रिसेवया अज्ञानाद्धतवा ज्ञानाद् उत्तमश्लोकनामयत् संकीर्तितम् अघं पुंसो धयेदेधो यथा नलः। यथा गतं वीर्यतमम् उपयुक्तं यदृच्छया अजानतोऽप्यात्मगुणं कुर्यान् मन्त्रोऽप्युदाहृतः। श्रीशुक उवाच तयेवं सुविनिर्णीय
धर्मं भागवतं नृप तं याम्यपाशान्निर्मुच्य विप्रं मृत्योरमुमुचन् इति प्रत्युदितायां या दूता यात्वा यमान्तिके यमराज्ञे यथा सर्वम् आचक्षुरनिन्धम द्विजः पाशाद्विनिर्मुक्तो गतभिः प्रकृतिं गतः ववन्ते शिरसा विष्णोः किङ्करान् दर्शनोत्सवः तं विवक्षुम् अभिप्रेत्य महापुरुषकिङ्कराः सहसा पश्यतस्तस्य तत्रान्तर्धदिर्येनघ अजामिलोप्यताकर्ण्य दूतानां यमकृष्णयोः धर्मं भागवतं शुद्धं त्रैविध्यं च गुणाश्रयम् भक्तिमान् भगवत्याशु माहात्म्यश्रवणाद्धरेः अनुतापो महानासीत् स्मरतो अशुभमात्मनः अहो मे परमं कष्टम् अबोधविजितात्मनः येन विप्लावितं ब्रह्म वृषल्यां जायतात्मनां दिङ्मां विगर्हितं सद्भिः दुष्कृतं कुलकज्जलं हित्वा भालां सतीं योऽहं सुरापामसतीमघां वृद्धावनाधौ पितरो नान्यबन्धु तपस्विनो अहो मयाधुना त्यक्तौ अकृतज्ञेन नीचवत् सोऽहं व्यक्तं पतिष्यामि नरके वृषदारुणे धर्मज्ञाः कामिनो यत्र विन्धन्ति यमयातनाः किमिदं स्वप्नाहोस्वित् साक्षादृष्टमिहाद्भुतं क्व याताध्यते ये मां व्यकर्षन् पाशपानयः अत ते क्व गता सिद्धाः चत्वारश्चारुदर्शनाः व्यमोचयन्नीयमानं बद्ध्वा पाशैरधो भुवः अतापि मे दुर्भगस्य विबुधोत्तमदर्शने भवितव्यं मङ्गलेन येनात्मा मे प्रसीदति अन्यथा म्रियमाणस्य नाशुचैर्वृषलीपतेः वैकुण्ठनामग्रहणं जिह्वा वक्तुमिहार्हति क्व चाहं कितवः पापो ब्रह्मज्ञो निरपत्रपः क्व च नारायणेत्येतद् भगवन्नाम मङ्गलम् सोऽहं तथा यतिष्यामि यतचित्तेन्द्रियानिलः यथा न भूयात्मानम् अन्धे तमसि मज्जये विमुच्यतमिमं बन्धम् अविद्याकामकर्मजं सर्वभूतसुहृच्छान्तो मैत्रः करुणात्मवान् मोचये ग्रस्तमात्मानं योषिन्मय्यात्ममायया विक्रीडितो ययैवाहं क्रीडामृग इवाधमः ममाहम् इति देहादौ हित्वां यज्ञार्थधीर्मतिं दास्ये मनो भगवती शुद्धं तत्कीर्तनादिभिः श्रीशुक उवाच इति जातसुनिर्वेदः क्षणसङ्गेन साधुषु गङ्गाद्वारं उपेयाय मुक्तसर्वानुबन्धनः स तस्मिन् देवसदन आसीनो योगमाश्रितः प्रत्याहृतेन्द्रियग्रामो युयोजमनात्मनि ततो गुणेभ्यात्मानं वियुज्यात्मसमाधिना युयुजे भगवद्धाम्नि ब्रह्मण्यनुभवात्मनि यर्युपारतदिस्तस्मिन्
अद्राक्षीत् पुरुषान् पुरः उपलभ्योपलब्धान् प्राग् ववन्दे शिरसा द्विजः हित्वा कळेवरं तीर्थे गङ्गायां दर्शनाधनो सद्यस्वरूपं जगृहे भगवत्पार्श्ववर्तिनां साकं विहाय सा विप्रो महापुरुषकिङ्करैः हैमं विमानमारुह्य ययो यत्र श्रियः पतिः एवं स विप्लावित सर्वधर्मा दास्याः पतिः पतितो गर्ह्य कर्मणा निपात्यमानो निरये हतौ व्रतः सद्यो विमुक्तो भगवन्नाम गृह्णन् नातः परं कर्म निबन्धकृत्तनं मुमुक्षतां तीर्थपदानुकीर्तनात् न यत् पुनः कर्मसु सज्जते मनो रजस्तमोभ्यां कलिलं ततोऽन्यथा य एवं परमं गुह्यम् इतिहासमघापहम् शृणुयात् श्रद्धया युक्तो यश्च भक्त्यानुकीर्तयेत् न वै स नरकं याति नेक्षितो यमकिङ्करैः यद्यप्यमङ्गलो मर्त्यो विष्णुलोके महीयते म्रियमाणो हरेर्नाम गृह्णन् पुत्रोपचारितम् अजामिळोऽप्यगाधाम किं न श्रद्धया गृह्णन्। ॐ इति भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे अजामिळोपाख्याने द्वितीयोऽध्यायः। नारायणाखिल गुरु भगवन् नमस्ते।